वेङ्कटपतेर्विष्णोः परां प्रेयसी तद्वक्षस्थलनित्यवासरसिकां तत्क्षान्तिसंवर्धिनी पद्मालङ्कृतपाणिपल्लवयुगां पद्मासनस्थां श्रियम् वात्सल्यादिगुणोज्ज्वलां भगवती वन्दे जगन्मातरम्। पद्मावती पाहि अलमेल् मंगा पद्मनाभप्रिया अलमेल् मंगा। श्रिये जाता श्रिय आनिर्याय श्रियं वयोजरिद्रभ्यो दधातु श्रियं वसाना अमृतत्वमायन् भवन्ति सद्यः समिधा मिदर्जोने श्रिय एवैनं तच्छ्रियामा दधाति सन्ततमृचावषट्कृत्यं सन्धत्तं सन्धीयते प्रजया पशुभिः य एवं वेद। ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। भूमिर्भूम्ना द्यौर्वरिणान्तरिक्षं महित्वा उपस्थिते देव्यदितेऽग्निमन्नादमन्ना यादधे आयङ्गौ प्रश्निरक्रमे तदनन्मातरं पुनः पितरं च प्रजन् सुवः ऋगं सद्धमविराजति वाक्पतङ्गायसि श्रिये प्रत्यस्य वहत्युभिः अस्य प्राणादपानत्यन्तश्चरतिरोचना व्याख्यन्महिषः सुवः यद्वा क्रुद्धः परोपमन्युना यदवर्त्या सुकल्पमग्ने तत्तव पुनस्त्वद्दीपयामसि यत्ते मन्यपरो तस्य पृथिवीमनुदध्वसे आदित्या विश्वे तद्देवा वसवश्च समाभरन् मेदिनी देवी वसुन्धरा स्यात् वसुधा देवी वासवी ब्रह्मवर्चसः पितॄणां श्रोत्रं चक्षुर्मनः देवी हिरण्यगर्भिणी देवी प्रसोदरी
सदने सत्यायने सीदा समुद्रवती सावित्री हनो देवी मह्यगी महोधरणी महोर्व्यतिष्ठा शृङ्गे शृङ्गे यज्ञे यज्ञे विभीषणी इन्द्रपत्नी व्यापिनी सुरसित इह वायुमती जलशयनी श्रियन्धाराजा सत्यन्धो परिमेदिनी परिधत्रङ्गाया विष्णुपत्नी महीं देवीं माधवीं माधवप्रिया लक्ष्मी प्रियसखी देवीं नमाम्यच्युतवल्लभा धनुर्धरायै विद्महे सर्वसिद्ध्यै च धीमहि तन्नो धरा प्रचोदयात् धनुर्धरायै विद्महे सर्वसिद्ध्यै च धीमहि तन्नो धरा प्रचोदयात् शृण्वन्ति श्रोणाममृतस्य गोपाम् पुण्यामस्या उपसृणोमि वाचम् महीं देवीं विष्णुपत्नीमजोर्या प्रतीतिमेनागम् हविषा यजामः त्रेधा विष्णुरुर्गाय विचक्रमे दिवं पृथिवीमन्तरिक्षम् तच्छृणैति श्रव इच्छमाना वन्यग्रश्लाघै यजमानाय गृह्णवती गृह्णाहि घृतवती सवितराधिपत्यै पयस्वतिरन्तिराशानो अस्तु ध्रुवादिशां विष्णुपत्न्यघोरास्येषाना सहसो यामनोता बृहस्पतिर्मातरिष्वतवायस्वन्धवानावाता अभिनो गृह्णन्तु विष्टम्भदिव धरुणः पृथिव्या अस्येषाना जगतो विष्णुपत्नी सन्नो मित्रः संवरुणः सन्नो भवत्वर्यमा सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्ति शान्ति
शन्नो मित्रः संवरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मावादिशम् ऋतमवादिशम् सत्यमवादिशम् तन्मावीत तद्वक्तारमावीत आवीन्मावीत् ॐ शान्ति शान्ति शान्तिः सहनावतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः नमो वाचे याचदिताय चानदिता तस्यै वाचे नमो नमो वाचे नमो वाचस्पतये नमः ऋषिभ्यो मन्त्रकृभ्यो मन्त्रपदेभ्यो मामृषयो मन्त्रकृत मन्त्रपतयः परा दुर्माहमृषे मन्त्रकृत मन्त्रपते परादा वैश्वदेवी वाचमज्जासकं शिवामदस्ताम् ज्येष्ठान् देवेभ्यः शर्ममेद्यो शर्म पृथिवी शर्म विश्वमिदं जगत् शर्म चन्द्रश्च सूर्यश्च शर्म ब्रह्म प्रजापति भूतं वदिष्ये भुवनं वदिष्ये तेजो वदिष्ये यशो वदिष्ये तपो वदिष्ये ब्रह्म वदिष्ये सत्यं वदिष्ये तस्मात् अहमिदमुपस्तरणमुपस्तृणमुपस्तरणं मे प्रजायै पशूनां भूयादुपस्तरणमहं प्रजायै पशूनां भूयासं प्राणापानौ मापातं प्राणापानौ माहासिष्ठं मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमती देवेभ्यो वाचमध्यासकं स्वश्रोषेण्या
वदन्तु ॐ शान्ति शान्ति शान्तिः तच्छंयोरावृणीमहे यज्ञाय गातुं यज्ञपतये दैवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ध्वंजिगातो भेषज सन्नो अस्तु द्विपदे सञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः सन्नो वातपवतां मातरिष्व सन्नस्तपतु सूर्यः निसम्भवन्तु नः सकुरात्रि प्रतिधीयताम् समुषाण यच्छतु समादित्य उदेतु नः शिवानः सन्तमा भव सुमृडीका सरस्वती मादेव्योमसन्दृशे क्रीडायैवास्त्वशिवास्तु मध्वा त्वमन्तो भूयास्ममाव क्षेत्स्मह्यवास्तस्य भूयात् योऽस्मान् द्वेष्टियं च वयं द्वेष्मः प्रतिष्ठासे प्रतिष्ठावन्तो भूयास्ममा प्रतिष्ठायाच्छेत्स्मह्य प्रतिष्ठस्य भूयात् योऽस्मान् द्वेष्टियं च वयं द्वेष्मः आवातवाहि भेषजं विवातवाहि यद्रपः हि विश्वभेषज देवानां दूत ईयसे द्वाविमौ वातौ वात आसिन्धोरापरावतः रक्षमे अन्य आवातु परान् न्यावातु यद्रपः यदतो वातते गृहे मृतस्य निधिर्हितः ततो न देहि जीवसे ततो न देहि भेषज ततो नो मह आवहवात आवातु भेषज शम्भर्मयो भोर्न हृदे प्रणआयोगं सितारिषते इन्द्रस्य गृहसितं त्वा प्रपद्ये सगुस्सा स्वाहा सहयन्मे अस्ति तेन भूः प्रपद्ये भुव भुव प्रपद्ये सुव प्रपद्ये भूर्भुव स्वव प्रपद्ये वायं प्रपद्ये नार्ता देवतां प्रपद्ये स्मारमाखणं प्रपद्ये प्रजापदे
प्रपद्य ॐ प्रपद्ये अन्तरिक्षमुर्वान्तरं बृहदग्नय पर्वताश्च ययावात स्वस्त्या स्वस्तिमान्तया स्वस्त्या स्वस्तिमानसानि प्राणापानौ मृत्युर्मापादं प्राणापानौ मामाहासिष्टं मयि मेधा मयि प्रजा मय्यग्निस्तेजो दधातु मयि मेधा मयि प्रजा मयेन्द्र इन्द्रियं दधातु मयि मेधा मयि प्रजा मयि सूर्यो भ्राजो दधातु युभिरक्तभिः परिपातमस्मानरिष्टेभिरश्विना सौभगेभिः तन्नो मित्रवरुण मामहन्तामदितिस्सिन्धः पृथिवी उदद्योः गजानश्चित्र अभवदोति सदा वृधः सखा गया सचिष्ठया वृता कस्त्वा सत्यो मदानाम् मगमहिष्ठमत्सदन्धसः दृढाचिदारुजेवसु अभीषु नः सखीनामविधा चरितॄणा शतं भवास्योतिभिः वयस्सु पर्णा उपसेदुरेन्द्रं प्रियमेधा ऋषयो नाधमानाः अपध्वान्तमोर्नुहि बुद्धिदक्षन्मध्यस्मान् निधयेव बद्धान् सन्नो देवीरभीष्टय आपो भवन्तु पीतये संयोरभिस्रवन्तु नः ईशानवार्याणा क्षयन्ते चर्षणेना अपोयाचामि भेषज सुमित्राण आप ओषधयः सन्तु धर्मित्रास्तस्मै भूयासुर्योऽस्मान् द्वेष्टियं च वयं विष्मः अपोहिष्ठामयो भुवस्तान ऊर्जे दधातना महेरणाय चक्षसे यो वः शिवतपोरसस्तस्य भाजयते हनः उषधीरिव मातरः तस्मा अरङ्गमामवो यस्य क्षयाय जिन्वथा आपो जनयथा चनः पृथिवी शान्ता साग्निना शान्ता सामे शान्ता सुचगं शमयतु
तद्वायुना शान्तम् तन्मे शान्तकं सुजगं समयतो शान्ता सादित्येन शान्ता सा मे शान्ता सुजगं समयतु पृथिवी शान्तिरन्तरिक्षगं शान्तिर्द्यौ शान्तिर्दिशः शान्तिरवान्तरदिशा शान्तिरग्निः शान्तिर्वायुः शान्तिरादित्यः शान्तिश्चन्द्रमा शान्तिर्नक्षत्राणि शान्तिरापः शान्तिरोषधयः शान्तिर्वनस्पतयः शान्तिर्गौ शान्तिरजा शान्तिरश्वः शान्तिर्पुरुषः शान्तिर्ब्रह्म शान्तिर्ब्राह्मणः शान्तिः शान्तिरेव शान्तिः शान्तिर्मे अस्तु शान्तिः प्रयाहगं शान्त्या सर्वशान्त्या मह्यं द्विपदे चतुष्पदे च शान्तिं करोमि शान्तिर्मे अस्तु शान्तिः श्रीश्चक्रीश्च धृतिश्च तपमेधा प्रतिष्ठा श्रद्धा सत्यं धर्मश्चैतानि तिष्ठन्तमनोत्तिष्ठन्तु मामागश्रीश्चक्रीश्च धृतिश्च तपमेधा प्रतिष्ठा श्रद्धा सत्यं धर्मश्चैतानि मामाहाशिषुः उदायुषा स्वायुषा दोषधीनागं रसेना पर्जन्यस्य सुस्मेनादस्थाममृतागम् दीक्षां व्याख्यास्यामः वर्णस्वरः मात्रा बलं सोमसन्तानः इत्युक्तस्येक्षाध्यायः सह नौ यशः सह नौ ब्रह्मवर्चसा अचदसंहिताया उपनिषदं व्याख्यास्यामः पञ्चस्वधिकरणेषु अधिलोकमधिज्योतिषमधिप्रजमध्यात्मम् तामहासंहिता इत्याचक्षते अजाधिलोक पृथिवी पूर्वरूपम् द्यौरत्तररूप आकाशः सन्धिः वायुसन्धान विद्यधिलोकम् अजाधिज्योतिष अग्निः पूर्वरूपम् आदित्य उत्तररूप आपः सन्धिः वैद्युतसन्धान विद्यधिज्योतिषम् अजाधिविद्या आचार्यः पूर्वरूपम् देवा
विद्यासन्धिः प्रवचनकंसन्धाने नित्यधिविद्या असाधिप्रज माता पूर्वरूपम् पितोत्तररूपम् प्रजासन्धिः प्रजननकंसन्धाने नित्यधिप्रजा असाध्यात्मा अधराहणुपूर्वरूपम् उत्तराहणरत्तररूपम् वाक्सन्धिः दिक्वासन्धान नित्यध्यात्मा इति मामहासगंहिताः स एव मेतामहासंहिता व्याख्याता वेदा सन्धीयते प्रजया पशुभिः ब्रह्मवर्चसेनान्नाद्येन सुवर्ग्येण लोकेन यश्छन्दसामृषभो विश्वरूपः छन्दोभ्योऽध्यमृतात् सम्बभूव समेन्द्रो मेधया स्पृणोतु अमृतस्य देवधारणो भूयास शरीरं मे विचर्षण जिह्वा मे मधुमत्तमा कर्णाभ्यां भूरिविश्रुव ब्रह्मणः कोशोऽसि मेधया पिहितः श्रुतं मे गोपाय आवहन्ति वितन्वाना सर्वाणाचिरमात्मनः वासागुंसि मम गावश्च अन्नपाने च सर्वदा ततो मे सृजमावह ओमसां पशुभिः सह स्वाहा आमायन्तु ब्रह्मचारिणः स्वाहा यशोचने सा निस्वाहा श्रेयानवस्य सोऽसानि स्वाहा तन्त्वा भगप्रविशानि स्वाहा समाभगप्रविश स्वाहा तस्मिन् सहस्रशाखे विभगाहन्त्वजिमृजे स्वाहा यथा प्रवतायन्ते यथा मासा अहर्जर एवं मां ब्रह्मचारिणः धातरायन्तु सर्वतः स्वाहा दिवेशासि प्रमाभाहि प्रमावज्य स्वाहा भूर्भुवस्वरिति वा एतास्तिस्रो व्याहृतयः आसामुहस्मैतान् चतुर्थे महाजमस्यः प्रवेदयते मह इति तद्ब्रह्मा सात्मा अङ्गान्यन्या देवताः भूरिति वा अयं लोकः भुवजित्यन्तरिक्षम् सुवरित्यसौ लोकः मह इत्यादित्याः आदित्येन वाव सर्वे लोका महीयन्ते भूरिति वा अग्निः भुव इति वायुः भुवरित्यादित्याः मह इति चन्द्रमाः चन्द्र
चन्द्रमसा वाव सर्वाणि ज्योतिगुंषि महीयन्ते भूरिति वारजः भुव इति सामानि सुवरिति यजोगंषि मह इति ब्रह्मा ब्रह्मणा वाव सर्वे वेदा महीयन्ते भूरिति वै प्राणः भव इत्यपानः सुवरिति व्यानः मह इत्यन्नम् अन्नेन वाव सर्वे प्राणामहीयन्ते तावायेताश्चतस्रश्चतुर्धा चतस्रश्चतस्रो व्याहृतयः आयो वेद सवेद ब्रह्मा सर्वेस्मै देवा बलिमावहन्ति तय एषोऽन्तर्हृतय आकाशः तस्मिन्नयं पुरुषो मनोमयः अमृतो हिरण्मयः अन्तरेण तालुके य एष स्तन इवावलम्बते चन्द्रयोनिः यत्रासौ केशान्तो विवर्तते यवाक्यशीर्षकपाले भूरित्यग्नौ प्रतितिष्ठति भव इति वायौ भूरित्यादित्ये मह इति ब्रह्मणि आप्नोति स्वराज्यम् आप्नोति मनसस्पतिम् वाक्पतिश्चक्षुष्पतिः श्रोत्रपतिर्विज्ञानपतिः एतत्ततो भवति आकाशशरीरं ब्रह्मा सत्यात्मप्राणारामं मन आनन्दम् शान्तिसमृद्धममृतम् इति प्राचीनयोग्योपास्वा दिव्यन्तरिक्षं ज्योतिषो वान्तरदिशाः अग्निर्वायुरादित्यश्चन्द्रमा नक्षत्राणि आप ओषधयो वनस्पतय आकाश आत्मा इत्यधिभूतम् अधाध्यात्मा प्राणो व्यानोपान उदानः समानः चक्षुश्रोत्रं मनोवाक्त्वके कर्ममागुंसग्स्नावास्थिमज्जा एतदधिविधाय ऋषिरवोचते वाङ् वा इदगुं सर्वम् वाङ्क्तेनैव वाङ्क्तज्ञस्पृणोति ते त्वमिति ब्रह्मा ओमितेदगं सर्वम् त्वमित्येतदनुकृतिः स्म वा अप्यश्रावये याश्रावयन्ति त्वमिति सामानि गायन्ति त्वं स्वमिति शस्त्राणि सकलं सन्ति त्वमित्यध्वर्यप्रतिकरं प्रतिगृह्णाति त्वमिति ब्रह्मा प्रसौति ओमित्यग्निहोत्रमनुजानाति ओमिति ब्राह्मण प्रवक्ष्यन्नाः ब्रह्मोपाप्नवानीति ब्रह्मैवोपाप्नोति ऋतं च स्वाध्यायप्रवचने च सत्यं च स्वाध्यायप्रवचने च तपश्च स्वाध्यायप्रवचने च दमश्च स्वाध्यायप्रवचने
प्रवचने च समश्च स्वाध्याय प्रवचने च अग्नयश्च स्वाध्याय प्रवचने च अग्निहोत्रं च स्वाध्याय प्रवचने च अतिथयश्च स्वाध्याय प्रवचने च मानुषं च स्वाध्याय प्रवचने च प्रजा च स्वाध्याय प्रवचने च प्रजनश्च स्वाध्याय प्रवचने च प्रजातिश्च स्वाध्याय प्रवचने च सत्यमिति सत्यवचाराधितरः तप इति तपो नित्यः पौरुषिष्टिः स्वाध्याय प्रवचने एवेति नागो मौद्गल्यः तद्धितपस्तद्धितपः अहं वृक्षस्य रेरिव कीर्तिः पृष्ठं गिरेरिव ऊर्ध्वपवित्रो वाजिनीव स्वमृतमस्मि प्रवीणगुंसवर्चस सुमेधा अमृतोक्षितः इति त्रिशङ्गर्वेदानुवचन वेदमनाच्याचार्यान्ते वासिनमनुशास्ति सत्यं वद धर्मं चरा स्वाध्यायान्मा प्रमदः आचार्याय प्रियं धनमाहृत्य प्रजादन्तं माव्यवच्छेत्सिः सत्यान्न प्रमदितव्यम् धर्मान्न प्रमदितव्यम् कुशलान्न प्रमदितव्यम् भोज्येन प्रमदितव्यम् स्वाध्याय प्रवचनाभ्यान्न प्रमदितव्यम् देवपितृकार्याभ्यान्न प्रमदितव्यम् मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव चान्यनवद्यानि कर्माणि तानि सेवितव्यानि न इतराणि यान्यस्माकं सुचरितानि तानि त्वयोपास्यानि न इतराणि एके चास्मच्छ्रेयागुंसो ब्राह्मणाः येषां त्वया सनेन प्रश्वसितव्यम् श्रद्धया देय अश्रद्धया देय श्रिया देय प्रिया देय धिया देय संविदा देय अथ गतिते कर्म विजिगित्सा वा वृत्तविजिगित्सा वा स्यात् एतत्र ब्राह्मणाः सम्मर्षिणः आयुक्ताः अलोक्षधर्मगामास्युः यथा ते तत्र वर्तेरन् तथा तत्र वर्तेथाः तथाभ्याख्यातेषु एतत्र ब्राह्मणाः सम्मर्षिणः आयुक्ताः अलोक्षधर्मगामास्युः यथा ते तेषु वर्तेरन् तथा तेषु वर्तेथाः एष आदेशः एष उपदेशः एषा वेदोपनिषत् एता
तदनुशासने एवमुपासितव्यम् एवमुचैतदुपास्य तन्नो मित्रः संवरुणः सन्नो भवत्वर्यमा तन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मावादिश ऋतमवादिश सत्यमवादिश तन्मामावीत् तद्वक्तारमावीत् आवीन्मा आवीत् वक्तारम् ॐ शान्तिः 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 सहनाववतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 ब्रह्मविदाप्नोति परम् तदेशाभ्युक्ता सत्यं ज्ञानमनन्तं ब्रह्मा यो वेद निहितं गुहायां परमे व्योमन् सोऽश्नुते सर्वान् कामान् सः ब्रह्मणा विपश्चितेति तस्माद्वा एतस्मादात्मन आकाशः सम्भूतः आकाशात् वायुः वायोरग्निः अग्निरावः अद्भ्यः पृथिवी पृथिव्या ओषधयः ओषधीभ्योऽन्नम् अन्नात् पुरुषः तवा एष पुरुषोन्नरसमयः तस्येदमेव शिरः अयम् दक्षिणः पक्षः अयमुत्तरः पक्षः अयमात्मा इदं पुच्छं प्रतिष्ठा तदप्येष श्लोको भवति अन्नाद्वै प्रजाः प्रजायन्ते याः काश्च पृथिवीगश्रुताः अथो अन्नेनैव जीवन्ति अथैनदपि गन्त्यन्ततः अन्नगं हि भूतानां ज्येष्ठम् तस्मात् सर्वौषधमुच्यते सर्वं वैदेन्नमाप्नुवन्ति येन्नं ब्रह्मोपासते अन्नगं हि भूतानां ज्येष्ठम् तस्मात् सर्वौषधमुच्यते अन्नात् भूतानि जायन्ते जातान्यन्नेन वर्धन्ते अद्यतेत्ति च भूतानि तस्मादन्नन्ददुच्यत इति तस्माद्वाये तस्मादन्नरसमयात् अन्योऽन्तर आत्मा प्राणमयः येनैष पूर्णः तवा एष पुरुषविध एव तस्य पुरुषविधता अन्वयं पुरुषविधः तस्य प्राण एव शिरः यानो दक्षिणः पक्षः अपानवुत्तरपक्षः आकाश आत्मा पृथिवी पुच्छं प्रतिष्ठा तदप्येष श्लोको भवति प्राणन् देवा अनुप्राणन्ति मनुष्याः पशवश्च ये प्राणो हि भूतानामायुः तस्मात् सर्वायुषमुच्यते सर्वमेव त आयुर्यन्ते ये प्राणं ब्रह्म
ब्रह्मोपासते प्राणो हि भूतानामायुः तस्मात् सर्वायुषमुच्यत इति तस्यैष एव शारीर आत्मा यः पूर्वस्य तस्मात् वाये तस्मात् प्राणमयात् अन्योन्तर आत्मा मनोमयः तेनैष पूर्णः तवा एष पुरुषविध एव तस्य पुरुषविधता अन्वयम् पुरुषविधः तस्य यजुरेव शिरः दक्षिणः पक्षः सामोत्तरपक्षः आदेश आत्मा अथर्वाङ्गिरसः पुच्छं प्रतिष्ठा तदप्येष एष श्लोको भवति గంధము పూసే వేలె కమ్మని మేన ఈ గంధము నీ మేని తావి కంటే నెక్కుడా గంధము పూసే వేలె కమ్మని మేన ఈ గంధము నీ మేని తావి కంటే నెక్కుడా అద్దము చూచే వేలే అప్పటప్పటికిని అద్దము నీ మోము కంటే అపురూపమా అద్దము చూచే వేలే అప్పటప్పటికిని అద్దము నీ మోము కంటే అపురూపమా ఒత్తిక తామర విరిని ఒత్తేవు కన్నులా ఒత్తిక తామర విరిని ఒత్తేవు కన్నులా దగ్గరి కన్నుల కంటే కమలము ఘనమా గద్దరి కన్నుల కంటే కమలము ఘనమా గంధము పూసే వేలె కమ్మని మేనా ఈ గంధము నీ మేని తావి కంటే నెక్కుడా బంగారు విట్టే వేలి పడతి నీ మేనింద బంగారు నీ తను కాంతి ప్రతి వచ్చిన బంగారు విట్టే వేలి పడతి నీ మేనింద బంగారు నీ తను కాంతి ప్రతి వచ్చిన ఉంగరాలేటికి నీ ఒడి కప్పు వేళ ఉంగరాలేటికి నీ ఒడి కప్పు వేళ పెంగళి మణులోని వేలిగోర బోలున పెంగళి మణులోని వేలిగోర బోలున గంధము పూసే వేలె కమ్మని మేనా ఈ గంధము నీ మేని తావి కంటే నెక్కుడా సవరమేటికి నే జడియు నీ నెరులకు సవరము నీ కొప్పు సరివచ్చిన సవరమేటికి నే జడియు నీ నెరులకు సవరము నీ కొప్పు సరివచ్చిన ఇవల జవులు నీకు నేలె వెంకటపతి సవరని తెమ్మోవి సవి కంటేనా ఇవల జవులు నీకు నేలె వెంకటపతి సవరని కెమ్మోవి సవి కంటేనా గంధము పూసే వేలె కమ్మని మేనా ఈ గంధము నీ మేని తావి కంటే నెక్కుడా గంధ
विना वेङ्कटेशं ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ